हरि ओम नमस्सर्वेभ्यः अद्य नवदशोत्तरद्विसहस्रतमवर्षस्य मार्च् मासस्य त्रिंशत्तमे दिनाङ्के गीतासोपानद्वितीयभागस्य एकत्रिंशत्तमी कक्षार्थं सर्वेभ्यः स्वागतम्। अत्र अग्रे पुनः कर्मणि क्रियापदरूपाणि इत्यस्मिन् विषये एव पुनः अन्य केचन धातवः सन्ति, तेषां धातूनां आदिवर्णः वकारः भवति। उदाहरणार्थं वद् इति स्वीकुर्मश्चेत् अत्र वकारः, अकारः, दकारः, अत्र आदिवर्णः वकारः अस्ति। अतः यदि वकारादिधातवः भवन्ति तस्य वकारस्य उकारः भवति, अतः वद् इत्यस्य उद् इति भवति, पुनः यते इति उच्यते। वद् इत्यस्य उद् प्लस् यते, उद् प्लस् यते उद्यते, सो वदति उद्यते। तथैव वच् इति धातुः, तत्र वच् इत्यस्य उच् इति भवति, तत् प्लस् यते, उच् प्लस् यते उच्यते। अत्र वच् इत्यस्य लट्लकार कर्तरिप्रयोगरूपं वक्ति, तत्समानकर्मणिप्रयोगरूपम् उच्यते। तथैव वप् धातुः, तत्र वप् कर्तरिप्रयोगे वपति, कर्मणि प्रयोगे वप् इत्यस्य उप् इति भवति, उप् प्लस् यते उप्यते। तथैव वह् इति धातुः, तत्र कर्तरिप्रयोगे वहति, कर्मणि प्रयोगे वह् इत्यस्य उह् इति भवति, उह्यते इति रूपं। तथैव अत्र वस् इत्यपि धातुः अस्ति, कर्तरिप्रयोगे वसति इति भवति, कर्मणि प्रयोगे वस् इत्यस्य उष् इति भवति, उष्यते इति रूपं। एवं यत्र वकारः वकारादिधातवः भवन्ति तेषां वकारस्य उकारः भवति। तथैव अत्र विशेषधातुः अपि एकः अस्ति, ह्वे, कर्तरिप्रयोगे आह्वयति इति, कर्मणि प्रयोगे आहूयते इति रूपम्। हरि ओम्। हरि ओम्। हरि ओम्। वच् वक्ति इत्युक्ते सार्थकः महोदय, वदति इत्येव अर्थः, वदति समानार्थमेव, समानार्थः। अस्तु महोदय। महोदय, वक्ति लट्लकाररूपाणि किम् अस्ति? अत्र वक्ति वक्तः, अनन्तरं वक्षि वक्तः वक्तः, वच्मि वच्वः वच्मः इत्येवं रूपाणि। वच्मि, धन्यवादः। अत्र अस्य धातोः कः विशेषः इत्युक्ते, अस्य व्याकरणरीत्या अस्य धातोः बहुवचनरूपं वचन्ति इति निष्पद्यते, परन्तु सः प्रयोगः कुत्रापि न दृश्यते इति विशेषः। धन्यवादः। अत्र यदि कर्मणि प्रयोगरूपं स्वीकुर्मः तद्रूपम् आत्मनेपदिवत् भवति इति वयं ज्ञातवन्तः। अत्र वन्दते इति आत्मनेपदक्रियापदमस्ति, तस्य रूपाणि वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। तथैव अत्र पठति इत्यस्य कर्मणि प्रयोगरूपं पठ्यते, तत्र पठ्यते इत्यस्य अपि रूपाणि आत्मनेपदरूपवत् भवन्ति। अत्र पठ्यते, पठ्येते, पठ्यन्ते, पठ्यसे, पठ्येते, पठ्यध्वे, पठ्ये, पठ्यावहे, पठ्यामहे इत्येवम् अत्र रूपाणि भवन्ति। अत्र एतावत्पर्यन्तं वयं पठ्यते, पठ्येते, पठ्यन्ते एतानि रूपाणि एव वयं प्रयुक्तवन्तः। अत्र उदाहरणार्थं रामः, अत्र बालकः पुस्तकं पठति, बालकेन पुस्तकं पठ्यते, बालकेन पुस्तकौ पठ्येते, बालकेन पुस्तके पठ्येते, बालकेन पुस्तकानि पठ्यन्ते। एवं प्रथमपुरुषस्य एव प्रयोगान् वयं दृष्टवन्तः। अग्रिम अभ्यासेषु वयम् अन्येषां रूपाणामपि वयम् अभ्यासं कुर्मः। अत्र अभ्यासार्थम् अत्र कानिचन वाक्यानि सन्ति। अत्र कर्तरिप्रयोगे बालकः पाठं पठति, अत्र तत्समानकर्मणिप्रयोगवाक्यं बालकेन पाठः पठ्यते। तथैव बालकौ पाठं पठतः, अत्र पुनः बालकाभ्यां पाठः पठ्यते, अत्र बालकाः पाठं पठन्ति,
बालकैः पाठः पठ्यते. अत्र पश्यामश्चेत् यद्यपि कर्तृपदस्य वचनपरिवर्तनं भवति, कर्मणि प्रयोगे धातोः अन्वयः कदा सर्वदा कर्मपदेनैव भवति. यदि कर्मपदम् अत्र एकवचने अस्ति अतः पठ्यते इत्येव भवति. यदि बालकैः इति बहुवचनं भवति तथापि क्रियापदं कर्मणि प्रयोगे एकव कर्मानुसारमेव भवति, कर्तृनुसारं न भवति. अत्र कर्तरि प्रयोगे कर्तृनुसारं भवति, बालकः पठति, बालकौ पठतः, बालकाः पठन्ति. यदि कर्मणि प्रयोगे बालकशब्दः यद्यपि बहुवचने वा द्विवचने वा भवति तथापि तत्र एकवचनमेव दृश्यते. किमर्थम् इत्युक्ते कर्मपदम् अत्र एकवचने अस्ति इति कारणेन. तथैव अन्यद् उदाहरणमपि पश्यामः. अत्र बालकः पाठौ पठति, अत्र कर्मपदस्य द्विवचनमस्ति, कर्तृपदस्य एकवचनमस्ति. सो कर्मणि प्रयोगे बालकेन पाठौ पठ्येते. अत्र पठ्येते इति किमर्थम् इत्युक्ते अत्र पठ्येते कर्मपदनुसारं भवति. अत्र कर्मपदं द्विवचने अस्ति अतः पठ्येते इत्यपि द्विवचने भवति, परन्तु बालकेन अत्र एकवचनमेव भवति. अत्र कर्तृपदम् एकवचने भवति, परन्तु कर्मणि प्रयोगे क्रियापदं कर्तृपदानुसारं न भवति, कर्मपदानुसारमेव भवति. तथैव अग्रिम उदाहरणं, बालकः पाठान् पठति, बालकेन पाठाः पठ्यन्ते. अस्तु, अनन्तरम् अत्र बालकः पठति. अत्र एतावत्पर्यन्तं कर्मपदं यदस्ति तदनुसारं क्रियापदस्य रूपाणि भवन्ति, परन्तु अत्र कर्मपदमेव नास्ति, बालकः पठति इत्येव वाक्यं. तर्हि तत्र नवरूपेषु किं रूपम् अत्र उचितं भवति इत्युक्ते, यदि कर्मपदं न भवति तर्हि प्रथमपुरुष एकवचनरूपमेव भवति. यदि बालकः पठति कर्मणि प्रयोगे बालकेन पठ्यते इति प्रयोगः. अस्तु, कर्मपदम् अस्ति चेत् कर्मपदानुसारं रूपाणि भवन्ति, यदि कर्मपदं न भवति तर्हि प्रथमपुरुष एकवचनरूपमेव तत्र भवति. अत्र एतावत्पर्यन्तं प्रश्नाः सन्ति वा? अस्तु, अग्रे गच्छामः. पुनः अत्र कानिचन अन्यानि उदाहरणानि सन्ति. अत्र रामः बालकं पश्यति, अस्य कर्मणि प्रयोगरूपवाक्यं रामेण बालकः दृश्यते. अत्र प्रश्नः नास्ति इति मन्ये, सरलवाक्यम्. अत्र पुनः अन्यद् वाक्यमस्ति, रामः त्वां पश्यति, राम सीस् यु. सो रामः त्वां पश्यति, अतः रामशब्दस्य तृतीयाविभक्ति कर्तृपदस्य, त्वाम् इति कर्मपदस्य प्रथमाविभक्ति, पश्यति इत्यस्य कर्मणि प्रयोगरूपम्. अतः रामेण त्वं दृश्यसे. अत्र पश्यामश्चेत् दृश्यते इति कर्मणि प्रयोगरूपं, दृश्यते, दृश्येते, दृश्यन्ते, दृश्यसे इति मध्यमपुरुष एकवचनरूपम्. अत्र सर्वदा क्रियापदं कर्मपदानुसारं भवति, अत्र कर्मपदं त्वम् इति मध्यमपुरुष एकवचने अस्ति, अतः दृश्यते इत्यस्य मध्यमपुरुष एकवचनरूपं दृश्यसे. यद्यपि रामः प्रथमपुरुषः भवतु, यदि अत्र त्वम् इति कर्मपदं मध्यमपुरुष एव अस्ति अतः मध्यमपुरुष एकवचन तत्समानमध्यमपुरुष एकवचनरूपप्रयोगः एव अत्र भवति. अतः रामेण त्वं दृश्यसे इत्युक्ते यु आर् सीन् बै राम. तथैव रामः युवां पश्यति, राम सीस् यु बोत्. अत्र पुनः रामेण युवां दृश्येत्थे. अत्र पुनः दृश्यते इत्यस्य रूपं कर्मपदानुसारं भवति, अत्र कर्मपदं मध्यमपुरुष द्विवचने अस्ति अतः तत्समानमध्यमपुरुष द्विवचनरूपं दृश्यते, दृश्येते, दृश्यन्ते, दृश्यसे, दृश्येत्थे. अतः दृश्येत्थे अत्र भवति, रामेण युवां दृश्येत्थे. यु बोत् हेर् सीन् बै राम. तथैव रामः युष्मान् पश्यति, राम सीस् यु आल्. अत्र पुनः युष्मान् इत्यस्य प्रथमाविभक्ति, राम इत्यस्य तृतीयाविभक्ति,
पश्यति इत्यस्य परिवर्तनम्। अत्र रामेण यूयं दृश्यत्वे, पुनः अत्र दृश्यते इत्यस्य रूपं कर्मानुसारं भवति। कर्मपदमत्र मध्यमपुरुष बहुवचने अस्ति, त्वं युवां यूयं, यूयम् इति बहुवचनरूपम्। अतः दृश्यते, दृश्यते, दृश्यन्ते, दृश्यसे, दृश्येथे, दृश्यध्वे। अत्र दृश्यध्वे इति मध्यमपुरुष बहुवचनरूपम्, अतः अत्र प्रयुक्तमस्ति रामेण यूयं दृश्यध्वे। सो यु आल् आर् सीन् बै रामा, तथैव रामः मां पश्यति, रामा सीस् मी। अतः माम् इत्यस्य द्वितीयाविभक्तेः पुनः प्रथमाविभक्तिरूपं भवति रामेण अहं दृश्ये। अत्र दृश्यते इत्यस्य उत्तमपुरुष एकवचनरूपं दृश्ये। अतः किमर्थमित्युक्ते अत्र अहम् इति कर्मपदं, सर्वदा एतावत्पर्यन्तम् अहम् इति कर्तृप्रयोगे वयं दृष्टवन्तः, कर्तृप्रयोगे कर्तृपदरूपेण वयं प्रयुक्तवन्तः, परन्तु अत्र अहमिति आब्जेक्ट् भवति, कर्मपदं भवति। अतः कर्मपदानुसारं क्रियापदस्य परिवर्तनं भवति, अतः रामेण अहं दृश्ये, ऐ एम् सीन् बै रामा, तथा प्रयोगः भवति। तथैव रामः आवां पश्यति, रामा सीस् अस् बोत्। अत्र रामेण आवां दृश्यावहे, सो वी बोत् आर् सीन् बै रामा। तथैव रामः अस्मान् पश्यति, अत्र रामेण वयं दृश्यामहे, सो वि आर् सीन् बै रामा। सो एवम् अत्र पश्यामश्चेत् अत्र नवरूपाणि अत्र भवन्ति, वन्दते वन्देते इत्येवं यानि नवरूपाणि भवन्ति तादृशानि दृश्यते इत्यस्य नवरूपाणि भवन्ति। दृश्यते, दृश्यते, दृश्यन्ते, दृश्यसे, दृश्येथे, दृश्यध्वे, दृश्ये, दृश्यावहे, दृश्यामहे। परन्तु स्मरामः एतत् सर्वमपि केवलं कर्मणि प्रयोगार्थमेव, अत्र यद्यपि अहं वा आवां वा वयं वा भवति, एतानि पदानि कर्मपदानि एव, न तु कर्तृपदानि इति वयं स्मरामः। अत्र प्रश्नः अस्ति वा? अस्तु, अग्रे गच्छामः। अत्र अग्रे एकः अभ्यासः अस्ति, पञ्चमः अभ्यासः, यथोचितेन कर्मणि प्रयोगेण रिक्तस्थानानि पूरयत। अत्र शिक्षकेन सह अत्र वद् इति धातुः, तस्य समानरूपम् उद्यते, शिक्षकेन सह उद्यते, वच् इति धातोः शिक्षकेन सह उच्यते, पुनः आह्वे इत्यस्य धातोः पुनः शिक्षकेन सह आहूयते इति प्रयोगः। अत्र पश्यामः तत्समानकर्तरिप्रयोगरूपाणि अपि वयं वदामः, शिक्षकः तं वदति, शिक्षकः तं वक्ति, शिक्षकः तं आह्वयति इति कर्तरिप्रयोगवाक्यानि। कर्मणि प्रयोगे शिक्षकेन सह उद्यते, शिक्षकेन सह उच्यते, शिक्षकेन सह आहूयते इत्येवं रीत्या षड् वाक्यानि वयं वदामः, प्रथमं कर्मणि प्रयोगे, अनन्तरं कर्तरिप्रयोगे। शिक्षकेन तौ उद्यते, शिक्षकेन तौ उद्यते, उद्येते, उद्येते, शिक्षकः तौ वदति, शिक्षकेन तौ उद्येते, शिक्षकः तौ वक्तः, शिक्षकेन तौ उच्येते, उच्येते, शिक्षकेन तौ उच्येते, कर्तरि शिक्षकः तौ वक्तः, वक्ति, वक्ति, शिक्षकः वक्ति, शिक्षकेन तौ आहूयते, आहूयेते, शिक्षकः तौ आह्वयति। सम्यक्। शिक्षकेन ते उद्यन्ते, शिक्षकेन ते
उच्यन्ते शिक्षकेन ते आहूयन्ते शिक्षकः शिक्षकः तान् उद्यन्ते सो तान् वदति शिक्षकः तान् तान् उच्यन्ते सो उच्यन्ते भक्ति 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 शिक्षकः तान् आह्वयति सम्यक् शिक्षकेन युवाम् उद्येते न त्वम् इति अपि भवति तत्र शिक्षकेन त्वं उद्येते उद्यसे उद्यसे शिक्षकेन शिक्षकेन त्वं उद्यसे शिक्षकेन त्वम् उच्यसे शिक्षकेन त्वम् आहूयसे शिक्षकः त्वं त्वां शिक्षकः त्वाम् उच्यते न वदति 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 क्षम्यतां वदति शिक्षकः त्वां उच्यते वक्ति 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 शिक्षकः त्वां आह्वयति आम् हरि ओम् शिक्षकेण युवाम् उद्येते उद्येते शिक्षकेण युवाम् उच्येते शिक्षकेण युवाम् आहूयेते शिक्षकः त्वं त्वां वदति युवामेव युवां वदति शिक्षकः युवां वदति शिक्षकः यूयं वक्ति युवां वक्ति शिक्षकः युवाम् आह्वयति सम्यक् शिक्षकेन यूयम् उद्यत्वेव सारी उद्यत्वे उद्यत्वे उद्यद्वे उद्यत्वे शिक्षकेन यूयम् उच्यत्वे शिक्षकेन उच्यत्वे शिक्षकेन यूयम् आहूयत्वे आहूयत्वे शिक्षकः युष्मान् वदति शिक्षकः युष्मान् वक्ति शिक्षकः युष्मान् आह्वयति उत्तमम् शिक्षकेन अहम् उद्ये शिक्षकेन अहम् उच्ये शिक्षकेन अहम् आह्वये आहूये आहूये शिक्षकः माम् वच्मि
न शिक्षकः मां वदति शिक्षकः वदति शिक्षकः वदति अस्तु शिक्षकः मां वदति शिक्षकः मां वक्ति शिक्षकः मां आह्वयति आह्वयति उत्तमम् आह्वयति शिक्षकेण आवाम् उद्यावहे शिक्षकेण आवाम् उच्यावहे शिक्षकेण आवाम् आहूयावहे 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 शिक्षकः आवाम् आवाम् आवामेव वदति वदति उत्तमं शिक्षकः आवां वक्ति शिक्षकः आवाम् आह्वयति उत्तमम् शिक्षकेन वयम् उद्यामहे शिक्षकेन वयम् उच्यामहे शिक्षकेन वयम् आहूयामहे शिक्षकः अस्मान् वदति शिक्षकः अस्मान् वक्ति शिक्षकः अस्मान् आह्वयति उत्तमम् तथैव अत्र अग्रिम अभ्यासः अपि अस्ति कोष्टकस्थैः यथोचितैः कर्मपदैः रिक्तस्थानानि पूरयत अत्र बालेन डैश घ्रायते अत्र बालेन पुष्पं घ्रायते अत्र पुनः कर्तरीवाक्यं वयं वदामः बालः पुष्पं जिघ्रति एवं वयं कर्मणि प्रयोगवाक्यं पुनः तत्समानकर्तरीवाक्यमपि वयं वदामः सेकेण्ड् वन् सर् कर्मकरेण भारः उद्यते सम्यक् कर्मकरः भारं वहति कृषकेण बीजानि उप्यन्ते कृषकः बीजान् वपति बीजानि वपति बीजानि वपन्ति वपति वपति अग्रिमवाक्यं मित्रेण उपायनानि दीयन्ते मित्रेण मित्रम् उपायनानि मित्रं ददाति उत्तमम् हरि ओम् अतिथिना डाश् पीयते अतिथिना जलं पीयते अतिथिः जलं पिबति उत्तमम् अग्रिमवाक्यं दुष्टेन डाश् निन्द्ये दुष्टेन अहं निन्द्ये दुष्टः मां निन्दति उत्तमम् महिलया आभूषणानि क्रियन्ते महिला आभूषणानि क्रीणाति महिला डैश् प्रेषयत्वे यूयं
प्रेषयत्वे भगिनी युष्मान् प्रेषयति उत्तमम् हरि ओम् कविना प्रकृतिः वर्ण्यते कविः प्रकृतिं वर्णयति उत्तमम् अधिकारिणा डैश सूच्यन्ते अधिकारिणा सूच्यन्ते उपायनानि न सेवकाः ओके सॉरी अधिकारिणा सेवकाः सूच्यन्ते अधिकारिणः सेवकान् सूचयन्ति किमर्थं बहुवचनम् अत्र कुत्र किमर्थं सूचयन्ति अधिकारिणः प्लूरल् न अत्र दशमवाक्ये सारी सारी तृतीया सारी अधिकारिणा सेवकान् अधिकारी सेवकान् सूचयति सूचयति उत्तमम् सैनिकेन देशः रक्ष्यते सैनिकः देशं रक्षति पित्रा त्वम् आहूयसे पिता त्वाम् आह्वयति उत्तमम् हरि ओम् धेनुभिः डैश चर्व्यते धेनुभिः तृणं चर्व्यते धेनुः तृणं चरति चर्वति मया अत्र एकवचनं वा बहुवचनं वा ओ चर्वन्ति पूर्णवाक्यं धेनुः धेनवः तृणं चर्व्यन्ति चर्वन्ति आम् चर्वन्ति अग्रिमवाक्यं मया देवः वन्द्यते अहं देवं वन्दे उत्तमम् धेनवः चरन्ति धेनुः चरति धेनवः चरन्ति न धेनुः चर्वति धेनवः चर्वन्ति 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 नाम न चीविङ्ग् चरति चरवन् चरन्ति न इट्स् नाट् चरति चर्वति मीन्स् चीविङ्ग् ओके थेङ्क् अद्यतनसङ्क्षेपः अस्मिन् पाठे संस्कृतिः संस्कृताश्रिता इत्यस्मिन् पाठे वकारादिधातूनां कर्मणि प्रयोगरूपाणि वयं दृष्टवन्तः यथा वद् इत्यस्य उद्यते वच् इत्यस्य उच्यते वस् इत्यस्य उष्यते वह् इत्यस्य उह्यते तथैव ह्वे इत्यस्य आहूयते इत्येवं रूपाणि वयं दृष्टवन्तः तथैव कर्मणि प्रयोगधातूनां लट्लकारनवरूपाणि दृष्टवन्तः यथा पठ्यते पठ्येते पुनः तत्समान अभ्यासान् अपि वयं कांश्चन कृतवन्तः इत्येवं वयम् अद्यतन कक्षां समापयामः वयम् अग्रिमकक्षायां वयं मिलामः सो दट्स् आल् फार् टुडे थेङ्क्स् फार् वाचिङ्ग् दिस् वीडियो आन्लैन् प्लीस् सब्स्क्रैब् टु दिस् चानल् sanskrit.today टु वाच् मोर् वीडियोस् लैक् दिस् and share this video with your friends and interested people or group and make use of the comment section to post answers to the queries or any you can try your own karmani prayoga sentences and post your sentences in the comment section
and you can also post feedback or suggestions about this session or the series. Click on the like button below the video to like this video. Thank you. Thanks for watching this video online. Let's meet in the next session. Dhanyavadaha.